ಹರೇ ಶ್ರೀನಿವಾಸ ಕಾರ್ತಿಕ ಮಾಸದಲ್ಲಿ ಪ್ರತಿನಿತ್ಯವೂ ಪಠಿಸಬೇಕಾಗಿರ್ತಕ್ಕಂಥ ಕಾರ್ತಿಕ ದಾಮೋದರ ಸ್ತೋತ್ರ ಈ ಸ್ತೋತ್ರವನ್ನು ಆಶ್ವಿನ ಮಾಸ ಹುಣ್ಣಿಮೆಯಿಂದ ಕಾರ್ತಿಕ ಮಾಸ ಪೂರ್ತಿ ಮುಗಿಯೋ ತನಕ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಾಯಂಕಾಲ ದೀಪವನ್ನು ಹಚ್ಚುವಾಗ ಸ್ತೋತ್ರವನ್ನು ಪಠಣೆ ಮಾಡಬೇಕು ಇದರ ವೈಶಿಷ್ಟ್ಯತೆ ಇದರಲ್ಲಿ ಪರಮಾತ್ಮನ ದಶಾವತಾರದ ಬಗ್ಗೆ ವಿವರಣೆಯನ್ನು ಕೊಟ್ಟಿದ್ದಾರೆ ಮತ್ಸಾಕೃತಿ ಜಯ ದೇವೇಶ वेद विभोदक कूर्मस्वरूपा मन्दर गिरिधरसूकर रूपा भूमिविधारक जय देवेश काञ्चन लोचन नरहरिरूपा का जय भो जय जय वामन बलिविध्वंसिन् दुष्टकुलान्तक जय विश्रव जय कंसारे यदुकुलतिलका जय वृन्दावनचर देवेश देवकिनन्दन नन्दकुमार जय गोवर्धन धरवत्सारे धेनुकभञ्जन जय कंसारे जय गोविन्द सत्यावल्लभ जय मुरभञ्जन पार्थसखे त्वम् भौम विनाशक दुर्जन हारिन् सज्जनपालक जय देवेश शुभगुणगणपूरित जय विश्वेश जय पुरुषोत्तम नित्यविबोधा भूमिभरान्तक का कारणरूपा जयखर देववरेण्या विधि सचरणाम्बुजकञ्जसुनेत्रा सकलसुरासुरनिग्रहकारिन् पूतनि मारण जय देवेश यद्रुविभ्रममात्रात्रदिदम् आकमलासनशम्भुविपाद्यं सृष्टिस्थितिलय मृच्छति सर्वं स्थिरचरवल्लभ सत्वं त्वं जय भो जय य जय गोपीकुचकुङ्कुमाङ्किताङ्गा पाञ्चाली परिपालन जय भो जय गोपीजनरञ्जन जय भो जय रासोत्सवरतलक्ष्मीष सतत सुकार्णव जय कञ्चाक्ष जय जननीकरपाश सुबद्धा नवनीतस्य सुरेश बालक्रीडनपरजय भो त्वं मुनिवरवन्दितपदपद्मेश कालियफणिपणमर्दन जय भो द्विजपत्न्यर्पितमत्सिविभोन्नम् क्षीराम्बुदिकृतनिलयन देव वरद महाबल जय जय कान्ता दुर्जनमोहक का बुद्धस्वरूपा सज्जन बोधक जय युगकृदुर्जन विध्वंस जय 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 भो जय विश्वाय जय जय भोजय विश्वात्म जय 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 भोजय विश्वात्म मंत्र पट कुरिया नीराजनम बुध घटि कायसिष्टायां स्नान कुया अन्यता अरक याति इति कामोदरस्त्र इति श्री सम्वादे श्री पंचरात्र गमे कार्तिक स्तोत्रम संपूर्णम श्री कृष्णार्पणमस्तु